द्विषष्टितमः सर्गः सर्गं 62 वनपालप्रदर्शनम्। तानुवाच हरिश्रेष्ठो हनुमान् वानरर्षभः अव्यग्रमनसो यूयं मधुसेवत वानराः अहमावारयिष्यामि युष्माकं परिपन्थिनः। श्रुत्वा हनुमतो वाक्यं हरीणां प्रवरोऽङ्गदः प्रत्युवाच प्रसन्नात्मा पिबन्तु हरयो मधु। अवश्यं कृतकार्यस्य वाक्यं हनुमतो मया अकार्यमपि कर्तव्यं किमङ्ग पुनरीदृशम्। अङ्गदस्य मुखात् श्रुत्वा वचनं वानरर्षभाः साधु साध्विति संहृष्टा वानराः प्रत्यपूजयन्। पूजयित्वाङ्गदं सर्वे वानरा वानरर्षभं जग्मुर्मधुवनं यत्र नदीवेग इव धृतं। ते प्रविष्टा मधुवनं पालानाक्रम्य वीर्यतः अतिसर्गा च पटवो दृष्ट्वा श्रुत्वा च मैथिलीं पपुः सर्वे मधु तदा रसवत्फलमाददुः। उत्पत्य च ततः सर्वे वनपालान् समागतान् ताडयन्ति स्म शतशः सक्तान् मधुवने तदा। मधूनि द्रोणमात्राणि बाहुभिः परिगृह्यते पिबन्ति सहिताः सर्वे निघ्नन्ति स्म तथा परे। केचित् पीत्वापविध्यन्ति मधूनि मधुपिङ्गलाः मधुचिष्टेन केचिच्च जग्नुरन्योन्यमुत्कटाः। अपरे वृक्षमूले तु शाखां गृह्य व्यवस्थिताः अत्यर्थञ्च मदग्लानाः पर्णान्यास्तीर्य शेरते। उन्मत्तभूताः प्लवगा मधुमत्ताश्च हृष्टवत् क्षिपन्ति च तदान्योन्यं स्खलन्ति च तथा परे। केचित् श्वेलां प्रकुर्वन्ति केचित् कूजन्ति हृष्टवत् हरयो मधुना मत्ताः केचित् सुप्ता महीतले कृत्वा केचित् धसन्त्यन्ये केचित् कुर्वन्ति चेतरत् कृत्वा केचित् वदन्त्यन्ये केचित् बुध्यन्ति चेतरत्। येऽप्यत्र मधुपाला स्युः प्रेष्यादधिमुखस्य तु तेऽपि तैर्वानरैर्भीमैः प्रतिषिद्धा दिशो गताः। जानुभिस्तु प्रकृष्टाश्च देवमार्गं प्रदर्शिताः अब्रुवन् परमोद्विग्ना गत्वा दधिमुखं वचः। हनूमता दत्तवरैः हतं मधुवनं बलात् वयं च जानुभिः कृष्टा देवमार्गं च दर्शिताः। ततो दधिमुखः क्रुद्धो वनपस्तत्र वानरः हतं मधुवनं श्रुत्वा सान्त्वयामास तान् हरीन्। इहागच्छत गच्छामो वानरान् बलदर्पितान् बलेन वारयिष्यामो मधुभक्षयतो वयं। श्रुत्वा दधिमुखस्येदं वचनं वानरर्षभाः पुनर्वीरा मधुवनं तेनैव सहसा ययुः। मध्ये चैषां दधिमुखः प्रगृह्य तरसातरुं समभ्यधावत् वेगेन ते च सर्वे प्लवङ्गमाः। ते शिलापादपांश्चापि पर्वतांश्चापि वानराः गृहीत्वाभ्यगमन् क्रुद्धा यत्र ते कपिकुञ्जराः। अथ दृष्ट्वा दधिमुखं क्रुद्धं वानरपुङ्गवाः अभ्यधावन्त वेगेन हनुमत्प्रमुखास्तदा तं सवृक्षं महाबाहुम् आपतन्तं महाबलम् आर्यकं प्राहरत्तत्र बाहुभ्यां कुपितोऽङ्गदः। मदान्धश्च न वेदैनम् आर्यकोऽयं ममेति सः अथैनं निष्पिपेशासु वेगवत् वसुधातले सभग्नबाहुरुभुजो विह्वलः शोणितोक्षितः। मुमोह सहसा वीरो मुहूर्तं कपिकुञ्जरः स कथञ्चित् विमुक्तस्थैः वानरैर्वानरर्षभः। उवाचैकान्तमाश्रित्य भृत्यान् स्वान् समुपागतान् एते तिष्ठन्तु गच्छामो भर्तानो यत्र वानरः। सुग्रीवो विपुलग्रीवः सह रामेण तिष्ठति सर्वं चैवाङ्गदे दोषं श्रावयिष्यामि पार्थिवे। अमर्षीवचनं श्रुत्वा घातयिष्यति वानरान्। इष्टं मधुवनं ह्येतत् सुग्रीवस्य महात्मनः पितृपैतामहं दिव्यं देवैरपि दुरासदम्
सवानरानि मान् सर्वान् मधुलुब्धान् गतायुषः घातयिष्यति दण्डेन सुग्रीवः स सुहृज्जनान् वध्याह्येते दुरात्मानो नृपाज्ञापरिभाविनः अमर्ष प्रभवो रोषः सफलो नो भविष्यति एवमुक्त्वा दधिमुखो वनपालान् महाबलः जगाम सहसोत्पत्य वनपालैः समन्वितः निमेषान्तरमात्रेण स हि प्राप्तो वनालयः सहस्रांशुसुतो धीमान् सुग्रीवो यत्र वानरः रामं च लक्ष्मणं चैव दृष्ट्वा सुग्रीवमेव च समप्रतिष्ठां जगतीम् आकाशान्निपपातः सन्निपत्य महावीर्यः सर्वैस्तैः परिवारितः हरिर्दधिमुखः पालैः पालानां परमेश्वरः सदीनवदनो भूत्वा कृत्वा शिरसि चाञ्जलिं सुग्रीवस्य शुभौ मूर्ध्ना चरणौ प्रत्यपीडयत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 62तमः सर्गः।